ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं प्राणान् नमो भगवते पुरुषाय तुभ्यं हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तम् भक्तानाम् एकदन्तमुपास्महे श्रीमहागणपतये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्री हयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। उमाकोमलहस्ताब्ज सम्भावितललाटकं हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजं वेट्रिवेल् मुरुगनक्क हर हरो हर भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। स्वामिये शरणमय्यप्पा कोमलङ्कूजनं वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम सायङ्काले वनान्ते कुसुमितसमये सैकते चन्द्रिकायां त्रैलोक्याकर्षणाङ्गं सुरवरगणिका मोहनापाङ्गमूर्तिम् सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्या सहस्रैः वन्देऽहं रासकेली रतमतिशुभगं वश्य गोपालकृष्णम् आनीलश्लक्ष्णकेशञ्ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दाद्रं कौस्तुभश्री परिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम् श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द मोक्षाभिसारमय भागवताख्यदध्नो नारायणीय नवनीतमहो गृहीत्वा मायामयौघपरितप्तजनाय योगात् नारायणावनिसुराय नमोऽस्तु तस्मै गंगा गीता च गायत्रपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्ययत्नान्यपि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिदधुर्षयस्तेषु मां सज्जयेथाः हरये नमः गोपिका जीवनस्मरण गोविन्द गोविन्द श्री पोन्नुगुरुवायूरप्पने शरणम् आनंद चिन्मयने शरणं चोटानिकर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन्नमस्ते सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम्
अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्वं यत्तत्पराभ्यामपरिगलनतो निर्मलन्तेन तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदाच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मां नो निष्कलस्त्वं सकलिति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्या तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमं शङ्कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधर ललितकला यावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलेनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजामित्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने नो चेज्जीवः कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां भोधिपूरे रमेरम् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषादैश्वर्यादीशतेम्ने जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्या स्वञ्चात्मा रामे वेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि सूर्यस्पर्धिकिरीटमूर्ध्वतिलकं प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटलश्रीवत्सदीपं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाकित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्खेरुहाम् काञ्चित् काञ्चन काञ्चिलाचितलसत्पीताम्बरां लम्बिनी आलम्बे विमलाम्बुजधृतिपदामूर्तिं तवार्थिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तकान्तनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतकं पुष्णाति विष्णो विभो तत्तादृक्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्त्वेष्वपि तेनास्यापत कष्टमच्युत विभो त्वद्रूपमान्योनक प्रेम स्थैर्यमयात चापलबलात्
चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकृते वेयं परश्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसत्सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचित्तसायनमयं चेतोहरं शृण्वताम् सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरेरानन्दमुच्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगत्वया कर्मज्ञानमयादृशोतमतरो योगीश्वरैर्गीयते सौन्दर्ये करसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रमवेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामनियतस्वधर्मचरणैः यत्कर्मयोगाभितम् तद्धूरेत्यफलैः यदोपनिषज्ञानोपलभ्यं पुनः तत्त्वव्याततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात् कामभक्तिरेव सततं स्वाधीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलबोधे भक्तिपथे तवाप्युचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वमृते विचित्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरि निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशस्तन्वती सद्यसिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेमप्रौढिरसादतातु ततरां वातालयाधीश्वर Sorry, Lalita ji, you're not unmuted, you're chanting. पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुन्नहन्तन्यान्मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्गायङ्गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव नहि लभ्यन्तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमैः शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति शस्वैरं सतत परिनिर्भात परिचित सदानन्दाद्वैत प्रसर परिमग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये अशेषत्क्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन्धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ
भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणौ श्रवणमपि ते चारुचरिते प्रभूता दिव्याधिप्रसभचलिते मामकरिदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चन्द्रोमाञ्चो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासन् दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद् वरद भगदभारं प्रशमयन् भवद्भक्तोस्तौ सौ झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीया अहं तावद्देव प्रहित विविधार्थ प्रलपितः पुरः क्लुप्ते पादे वरद तव नेक्ष्यामि दिवसा यथा शक्ति व्यक्तं नतिनुति निषेवा विरचयन् कल्यता मम कुरुष्व तावतीं कल्यते भवतु उपासनेयया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढदादिवीर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयाददापहृत्या स्महे भवतुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेम दिशणां मुहुर्मुहुः तेन भक्तिरसमन्तराद्रदाम् मूर्ध्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुःसुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकल मूर्तिमीदृशीम् उन्मिषन् मधुरदाहृतात्मनाम् सान्त्रमोदरसरूपमातरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युता वार भीमहि च धारणादिकम् इत्थमभ्यसन त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिकां गताः सञ्चरेम शुक नारदादिवत् त्वत्समाधिविजये तु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत् यजशुषुम्नया शनैः लिङ्गतेऽहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्द्रमेव करणैर्निरीयते अग्निवासरवलक्षपक्षकैः रुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्तितोत्तमहरालये यदा शेषवक्त्रदहनोष्मणार्द्रदे ईयते भवतु पाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतः प्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते
संविद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलज्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकदया विशंसुकी यातिथे पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रेक्षये मायायाङ्गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च सदा मृदुञ्च समभून्नान्वो नरास्त्रे स्थितिः तत्रैकस्तवमशिष्यथा किल परा नन्दप्रकाशात्मना कालकर्म गुणा च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवत्सम्भवः एवं च द्विपरार्थकाल विगता विश्वांसि सृक्षात्मिकां बिभ्राणेतयि शुक्षुभे त्रिभुवनि भावाय माया स्वयं माया खलु कालशक्तिरखिला तिष्ठंश भावेऽपि च भ्रातुर्भूय गुणान् विकास्य विदतु तस्याः सहाया क्रियां माया सन्निहितोऽपि प्रविष्ट वपुषा साक्षीति गीतो भवान् भेतैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संशोचिता स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित् युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महान् खल्वसौ सम्पृष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणात्क्रमात् त्रिविधात्थमासाद्य वैकारिको भूयस्तैजसतात्म साविति भवन्नात्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदृशा बाधार्कपाशश्विनौ वह्नीन्द्रियाच्युतमित्रकान् विदुविदस् श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृति मिलच्चित्ताख्यवृद्ध्यन्वितन् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसदो दशेन्द्रियगणस्तत्तात्मसां पुनः तन्मात्रं नभसो मरुत्पुरपदे शब्दो जनित्वद्बलात् सब्ध्वात्वोम ततः सर्जित विभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोत् चरसन्तो यञ्च गन्धं महीम् एवं माधव पूर्वकलनाद् आदाद्य धर्मान्वितं भूदग्राममिमं त्वमेव भगवन्
प्राकाशतस्यात्मसात् ये ते भूतगणास्थेन्द्रियगणा देवा जाता पृथक् नो चेकुर्भुवनाण्ड निर्मित विधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुत गुणतत्त्वान्यमून्यान् विशन् श्रेष्ठाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यथाः अण्डन् तत् खलु पूर्वचिष्टसलिले तिष्ठत्सहस्रं समाह निर्भिन्दन्नत्कृताश्च दुर्दश जगद्रूपं विराडाह्वयम् साहस्रैकरपादमूर्धनिवहै निःशेषजीवात्मको निर्बाधोषि मरुत्पुरादिपसमान् त्रायस्य सर्वामयात् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलं वदन्ति पादोद्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलन् वितलातले द्वे शोणितलं जघनमम्बरमङ्गनाभिर्वक्षश्च चक्र निलयस्तव चक्रपाणे ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्र पदमीश्वर विश्वकन्द चन्दंसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन्द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽस्वि युगलन्तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोस्तौ तारागणाश दशनाशमनश्च दंश्रा माया विलास हसितं स्वशितं समीरो जिह्वा जलं वचनमीश शकुन्त पंक्तिः सिद्धादय स्वरगणा मुखरन्ध्रमग्निर्देवा भुजस्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सु दंशोरव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्धे शेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युस्त्रसैन्धव मुखागमनन्तु कालः विप्रादिवर्णभवनं वदनाब्ज बाहु चारुरुयुग्मचरणं करुणाम्बुदेते संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यसरित्समुदयस्तरवश्य रोमजीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् एवं देव
चतुर्दशात्मकजगद्रूपेण जातः पुनस्तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यंशं सन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूत्पीतरजो विकारविकसन्नानासि शिक्षारसः सोऽयं विश्वविसर्गदत्त हृदय सम्पश्यमान स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिष्टवश्रुतिसुखं कुर्वं तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु दीक्षद्किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्र तपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते घाते जगद्भ्यो बहिः शोकक्रोध विमोह साध्वसमुखा भावा सुदूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामावदातद्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधो नक्तपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैरभिवृता विद्युल्लतात्कुल्यया विश्वोन्मादन हृदय गात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैकरुकुतुका लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पद्वीप्राकृति श्रीवत्साङ्कितमातकौस्तुभमनिच्छायारुणं कारणं विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभ्योर्भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशा आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वतो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानन्तदापादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतन्त्वां भजे आतां वे चरणे विनम्र मथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढ स्वयं सृष्टौ तौ समुदैरयस्य भगवन्नुल्लासयोल्लाघताम् एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्ध जन्मा ब्रह्मा भूयस्त्वत्तयेवाप्य वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युग सहस्रमितान्यहानि तावन्मिता च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैर्नैमित्तिक प्रलयमाकुरतोऽस्य रात्रिम् अस्मादृशं पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः
पञ्चाशदब्दमधुना स्वभयोध्वरूपम् एकं परार्थमतिरिच्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत्विलासान् दिनावसाने च सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति जत्वच्छतरं समीयुस्ततेत्तमेका नवमास विश्वम् तवैव वेशे फणिराजिशेषे चलैकशेषे भुवने स्म शेषे आनन्दसान्द्रनुभवस्वरूपः स्वयोगनिद्रा परिमुत्रितात्मा कालाक्षशक्तिं प्रलया वसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिं व्रजेन तत्राखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाक्षशक्ति प्रथम प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तथा दृष्टिं ततस्त्वदीया दयिनाभिरन्ध्रात् उतञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुगुद्मलन्ते कलेबरातोयपदे प्ररूढं बहिनिरीतं परितस्फुरद्भिः स्वधामभिद्वान्तमलन्यकृन्तत् संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासी स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धि वातालय वास विष्णो अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धि वातालय वास विष्णो अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धि वातालय वास विष्णो स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजां महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजौ समजनीति चिन्तामगात् अमुष्य हि सरोरुहत् किमपि कारणं सम्भवेदिति स्म कृतनिश्चय स खलु नालरन्ध्राध्वना स योगबलविद्यया समवरूढवान् प्रौढधी स्वदीयमतिमोहनं न तु कले परं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमोन्मादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोलसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत् कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं कलतलोल्लसत् कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवनन्निर्मितौ कर्मठामिति द्रुहिणवर्णित स्वगुणमौहिमा पाहि मां लभस्व भुवनत्रयी रचनदक्षतामक्षतां ग्रहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरुत्युत्कटेत्युदीर्य गिरमादधा मुदितचेतसंवेदसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान्
अवाप्य च तपोबलम् अतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः। वैकुण्ठवर्धित बलोऽथ भवत्प्रसादादम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चान् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतेरज्ञानवृत्तिमिति पञ्चविधांस सृष्ट्वा उद्दामतामस पदार्थ विधान धूनस्तेने त्वदीय चरण स्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकंसनन्दं भूयः सनातन मुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पाद भक्तिरसिका जगृहुर्णवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशः वयतया च विभिन्न रूपं रुद्रं विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्ट भयकादृति रुद्र संघ सम्पूर्यमाण भुवनत्रय भीत चेताः मामा प्रजासृज तपश्चर मङ्गलायेत्याचष्टतं कमल भूर्भव दीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिस्तद्रागिरः क्रतुमुनिः पुलः पुलस्त्यः अंगादजायत भृगुश्च वसिष्ठ दक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाण्युं विधाय विधिरङ्गज संकुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैः तनूजैरुद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजानन गणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्ग वृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धि रोगान् क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैरनेकवापि मणिमन्दिरैश्च अनूपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्विदृक्षून् भवनं विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नास्तिवती नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वराव आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्राननन्यनाथावत पार्षदौ तौ सौरम्भयोगेन भवस्त्रिभिर्मानुपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं
वृषान्यरुन्धां निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियान् क्ष्म्यां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयंस्त्वां भक्तैकदृश्च सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानौ सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूरम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तादद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष भवन्तमुच्चैर्विस्मेरतां विधिरगात् सह सूनुभिः स्वैः कोशावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्थित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुभुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयस्तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवाल्लधिरवाङ्मुखघोरघोणः तोर्णप्रदीर्ण जलदः परिघूर्ण दक्ष्णा स्तोत्रन्मुनीन् शिशिरयन्नवते धृतत्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रं भ्राम्यतिमिङ्गिलकुलं कलुपोर्मिमालम् आविश्य भीषणरवेण रसातलस्थानाकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशिताञ्झटिटिकूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधाः सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इव धिकपीवरात्मा उद्धूत घोर सलिलाज्जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् हिरण्याक्षं तावत् वरद भवदन्वेषण परं चरन्तौ संवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचेनन् तञ्जमपि निन्दंस्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीन् प्रभो कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथो भवन्तौ सम्प्रापत् धरणिधरमुद्यन्तमुदगात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्ठा मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् खटघटरवोद्भुष्टवियता रणालोकोत्सुक्यात् निलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिषे गदोन्मर्दे तस्मिन् तव खलु गदा यान्दिति भुवः गदाघातात् भूमौ चटिति पतिताया महः भोः
मृदुस्मेरास्यस्त्वन्दनुजकुल निर्मूलनशनं महाचक्रं स्मृत्वा करभुवि दधानेरुरुचिषे ततः शूलं कालप्रतिमरुषि दैत्ये विसृजति त्वैच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदंस्त्वां समतनोत् गलन्माये माया स्वै किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो मायाचक्रे वितत घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्रन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपतमूले निरवधिः महाकाय सोऽयं तव चरणपातप्रमथितः गलत्रक्तो वक्त्रादपतदृशिभिः श्लाघितः तदा त्वामुद्दाम प्रमदभरविद्योतिहृदया मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरैडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं परदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यौ सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसोनिसर्गरम्यं भगवंस्त्वामयुतौ समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्नवापि पुत्रीः कपिलं च सुतौ स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात् कर्दममागत्य प्रतीक्षं मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्व्रतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादं सपुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमथव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरितित्वं देवहूत्यै न्यगादीः प्रकृति महदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरितित्वं देवहूत्यै न्यगादीः प्रकृतिगत गुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यवेयात् कपिलतनुरितित्वं देवहूत्यै न्यगादीः
विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुललितमालौ शीलयेतानुदेवं कपिलतनुरितित्वं देवहोत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः साहि मृत्योर्विजेत्री कपिलतनुरितित्वं देवहोत्यैन्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरितित्वं देवहोत्यैन्यगादीः युवति जठरकिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरितित्वं देवहोत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाग्रोपगामिने मयि निहितमकामं कर्म तूतपथार्थं कपिलतनुरितित्वं देवहोत्यैन्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतिनुतिमनुगृह्य त्वं गतो योगसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्य परम किमु बहुक्त्या त्वत्पदाम्भोज भक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं तद्विधूयामयान्मे कुरु पवनपुरेश त्वय्युपाधत्स्व भक्तिम् दक्षो विरिञ्च तनयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रया दशत दधौ पितृषु स्वदां च स्वाहौ हविर्भुजि सतिं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदितः क्रतुतुर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुः सुरौगाः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द दैत्यौ सहस्र कवचं कवचैः परीतं साहस्रवत्सर तपः समराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोतते समत्तपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमानम् कामो वसन्तमलया नीलबन्धुशाले कान्ताकटाक्ष विशिकैर्विशकद्विलासीः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीरुस्त्वयात जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्त सुराङ्गनाहो मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलः किल मोहमापुः दत्तं त्वया च जगृहस्त्रपय्यैव सर्वस्वर्वासि गर्व शमनीं पुनरुर्वसीं ताम् दृष्ट्वोर्वसीं तव कथञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्त रमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्ण तनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजन्तो नात्यदृशस्त्वयि च कष्टमाशान्तिरासीत् येन व्यरुन्ध सबवत्तनुमेव शर्वं यज्ञे च वैरपि शून्ये स्वसुतौ व्यमानीत् कृद्देशमर्दितमकसत्कृत्तशीर्षो देवप्रसादितहरादतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश उत्तानपाद नृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्निरतामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा
त्वामेव नित्यमगतिः शरणं गतोऽभूत् अङ्के पितुः सुरुचिपुत्रं कमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतो धीरोक्षन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या तुष्यन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहितः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मंत्र मार्गस्त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदयेन गरीङ्गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पित मनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबल निरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत् करुणार्द्रचेताः तद्रूपचिद्रसनिलीनमतेः पुरस्तादाविर्बभूवि तदविभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितं तं त्रिभ्यान्निमग्नमिव रूपरसायनेते तुष्टोषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तती यभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्योचषे त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः प्रेमे चिरं भवदनुग्रहः पूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदयाद्धनतादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समन् ध्रुवपदे मुदितो यमास्ते एवं स्वभित्य जनपालनलोलधीस्त्वं वातालयाधिपरनिन्धुमवामयोगान् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय जातस्य ध्रुवकुल एव तुङ्गकीर्तेरङ्गस्य व्यजनिसुतः सवेन नामा यद्दोषव्यथितमतिः स राजवर्यस्त्वत्पादे निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेणः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरंसीत् सम्प्राप्ते हितकथनाय सापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनाय वेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भावि भूरिवीर्यः वेणाद्या कबलित सर्पदन्धरित्रीमाक्रान्तन् निजधनुषात् समामकाशीः भूयस्तान्निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमदूदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन्नारब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्यनीचवेषः कृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनौ हरन्तं
वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुपैक्षता स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानौ सनकमुखोदितं दधानः स्वात्मानौ स्वयमगमो विना वनान्तसेवी तत्तादृक्पृथुर्वपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् पृथोस्तु नक्ता तु धर्म कर्मठः प्राचीन बर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुराणिव पितुस्य सृक्षा विरतस्य शासनात् भवत्तपस्य विरता दश अपि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरौ सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमितौ समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्तमतस्तवस्तवम् स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतौ समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहंसा निरतोऽपि पावितः पितापि तेषां ग्रहयात नारद प्रदर्शितात्मा भवदात्मसाययौ कृपाबलेनैव प्रचेतसां प्रकाशमागाः पदगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरदञ्चितद्युतिः प्रचेतसां तावत् याचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्भि चिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् वृथा दहन्तो द्रुहिणेन वारिताः कृमैश्च दत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारद लब्धया दिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि मां नमः पार्वतीपतये हर हर महादेव प्रियव्रतस्य प्रियपुत्रभूतादाग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्टै कृतयज्ञकर्मा अभिष्टुतुस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाण स्थिरो दधाबर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूरुषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः बोलो श्री ऋषभदेव भगवान की जय त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्ष कृतादमर्षाद्ववर्ष नास्मिन्नर्चनाभवर्षे यथा तदा त्वं निजयोगशक्त्या स्ववर्षमेन द्वैवधास्सु वर्षम् जितेन्द्र दत्तां कमनीं जयन्तीमथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजानेषां चिदीशो भरतोऽग्रजन्मा तवा भवन् योगी वरानवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्रास्तपो बलाभूसुरभूयमीयुः त्वासुतेभ्योऽथ मुनीन्द्र मध्ये विरक्तिभक्त्यान्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिमथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्ना महीमहीनात्मरसाभिलीनः शयुवृतं गोमृगकाकचर्यां चिरञ्चरन्नाप्य परं स्वरूपं गवाहृताङ्गः कुटकाचले त्वं तापान् ममा कुरु
वातनाथ तापान् ममापा कुरु वातनाथ मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधान वनिता जनमात्र भाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं संकर्षणात्मकमधीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तं वर्षे प्रतीचिललितात्मनिकेतुमाले लीला विशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्ये हृदि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मय समाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंश्राग्रहृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैस्त्वं साङ्ख्य सांख्यनो योगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयिशाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्नि रूपं क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडु प्रखरैग्रहैश्च पृच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमार वपुषा महतामुपास्यः सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिर्जुष्टं भजे हरगदान् गुरुगेहनाथ अजामिलो नाम महीसुरः पुराचरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनर्दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् धिया पुरामनाक् त्वत्स्मृतिवासनाबलात् जुहाव नारायण नामकं सुतं दुराशयस्यापि तदात्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे
अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भय्याकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं इति प्रभो त्वत्पुरुषा बभाषिरे इतिरितैराम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमस्त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धि कामः आविर्बभूविथ तदालसदष्टबाहुः तस्मै वरं ददिततां च वधूम् असिक्नीं तस्यात्मजा स्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्रवासमृषये समुमोच शापम् भक्तोत्तमस्त्वऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिस्सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहन् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधरादिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्व भजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगुणावृतेन गणावृतेन प्रादुर्भवन्न चिरतो नृतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरौप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन् उमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वम् उपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे तुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वम् अवमां पवनालयेश हिरण्याक्षे पौत्रे प्रवरवपुषा देव भवदा अदेशोकक्रोधग्लबिदधृतिरेदस्य सहजः हिरण्यप्रारम्भः कचिपुरमरारादि सदसि प्रतिज्ञामादेने तव किल वधार्थं मधुरिपो विदातारं घोरं सकलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरकमृगाद्यैरनिधनम् वरल्लब्ध्वा तृप्तो जगदिगभवन्नायकमितं परिक्षुन्दन्निद्राधरददिवन् त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य चरिभोर्बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा न तन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायादं मत्वा सकलु जितकाशी निववृते तदोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे रधिगत भवद्भक्तिमहिमा
स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणतां सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुविरशिशिक्षच्चिरममुं गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमित्यवाकुर्वन् सर्वन् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टेऽथ तनये भवद्भक्तिं वर्याविगतति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमधिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सचूलैराविद्धः सुबहुमथितो दिग्गजगणैर्महासर्पैर्दष्टोऽप्यनशन गराहारविदुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत तदशङ्काविष्टः स पुनरधिदुष्टोऽस्य जनकः गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरुश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रगरमखिलं त्वत्स्तुतिपरं रुषान्दः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगदाञ्चापि सबलं स एव त्रैलोक्यं सकलमिति धीरो यमगधीः हरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भन् चलितकरवालो दिदिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन्नाघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वा यं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चरितोऽप्यम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासौरम्भिणि स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोम विकसद्वर्ष्मा समाजृम्भथाः तप्तस्वर्णसवर्णघूर्णदतिरूक्षाक्षं सटाकेसर प्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयात्तवेदं वपुः व्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महा जिह्वा निर्गम दृश्यमान सुमहा दंष्ट्रायुगोड्डामरम् उत्सर्पध्वलिभंग भीषण हनु ह्रस्वस्थवीयस्थर उत्सर्पध्वलिभंग भीषण हनु ह्रस्वस्थवीयस्तर ग्रीवं पीवरदोषतोद्गत नख क्रूरांशु दूरोल्बणम् व्योमोल्लंघि घनाघनोपमघन प्रध्वान निर्धावित स्पर्धा लुप्रकरन्नमामि भवतस्तन्नारसिंहौ वपुः भ्राम्यद्गदा भीषणं दैत्येन्द्रं समुपाद्रवन्तमधृथा दोर्भ्यां पृथुभ्याममुं वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतन्त्वामहो भ्राम्यन्तन्दिति जाधमं पुनरपि प्रोद्गृह्य दोर्भ्याञ्जवात् द्वारे थोरुयुगे निपात्य नखरान् व्युत्खाय वक्षो भुवि निर्भिन्दन्नधिगर्भ निर्भलगलद्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमि विकम्पितां बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ
तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये सभमिद्धकोपमुषितं दुर्वार गुर्वारवम् अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतस्तस्या कामधियोऽपि ते निथवरल्लोकाय चानुग्रहम् एवन्नाटितरौद्रचेष्टित विभो श्रीतापनीयाभिदश्रुत्यन्तस्फुटगीत सर्वमहिमन्नत्यन्त शुद्धाकृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजस्त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्धूतिः संहृतः क्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शक्त्वाथैनं प्रत्यगात् सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजि त्रिकूटे क्रीडन् छैले यूथपोऽयं वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान् न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनौ हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां त्वत्सेवाया वैभवा दुर्निरोधं युध्यन्तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैक्राग्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं यथास्त्वम् आर्तिव्यक्त प्राप्तन ज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगातार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यं यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं सार्धं गतस्त्वं धृष्ण्यं विष्णो पाहि वातालयेश दुर्वासासुरवनिताप्त दिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्र प्रतिमृदितेश शापशक्रं काक्षान्तिस्त्वदितरदेवतां शजानां शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्यः कमलजमेत्य सर्वदेवा निर्वाण प्रभव समं भवन्तमापुः ब्रह्माद्यै सुतमहिमा चिरन्तदानीं प्रादुषन् वरद पुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति
पर्यशास्त्वम् सन्धानं कृतवती दानवैसुरौघे मन्थानन्नयति मदेन मन्दराद्रिम् पृष्टेऽस्मिन् वदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं वनिहितवान् पयोधौ आधाय धृतमतवासिकीं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मतन विधौ सुरसुरस्तैर्व्याजा त्वं भुजग मुखे करो सुरारीन् शुब्धाद्रौ शुभित जलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथित तमेषु तत्प्रियैषी प्राणैषि कमठतनुं कठोर पृष्ठाम् सदा सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद वज्राति स्थिरतर कर्परेण विष्णु विस्तारात् परिगत लक्ष्य योजनेन अम्बोधिः कुहर गतेन वर्ष्मना त्वं निर्मग्नौ क्षितिधरनाथ मुनिनेत उन्मग्ने जटिति तदा धराधरेन्द्रे निर्मेतुर्दृढमिह सम्मदेन सर्वे आविश्य द्वितयगणेऽपि सर्पराजे वैवश्यन् परिशमयन् न विवृद्धस्तान् उद्धाम भ्रमण जवो न मदगरीन्द्रन् यस्तैकस्थिरतर हस्त पंकजं त्वाम् अभ्रान्ते विधि गिरिशादयः प्रमोदात् उभ्रान्तानुनुवु रूपान्त पुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देव वारिवाहा प्रावर्षन अमर गणान दैत्य संगान उद्भ्राम्य बहुतिमिन नक्र चक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुग कृष्ट सर्पराज संराजन् पवनपुरेश पाहि रोगात् गर्गलन्तरलानलं पुरस्तात् चलथेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् ॐ श्रीनीलकण्ठाय नमः विमतत्सु सुरासुरेषु जाता सुरभिस्तामृषिसून्यथा श्रीदामन् हयरत्नमभूदते भरत्नं द्युतरुश्चाप्सरसस्सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलाम् अवलोक्य यं विलोलः सकलोऽपि स्पृहयां बभूव लोकः ॐ श्री महालक्ष्म्यै नमः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारेत् सकलोपहृताभिषेचनीयैः ऋषयस्त्वं श्रुतिघैर्विरप्यसिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामराधयोन्वभूषन् वरनस्रजमात भृङ्गनाथां हदति सा कुचकुम्भमन्दयान पदशिञ्जितमञ्जुनूपुरा त्वं कलितव्रीलविलासमाससाध गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽन्प्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यणयापि दिव्यमाला उरसा तरसा ममाणिथैनां
भुवनानां जननी अनन्यभावाम् त्वदुरो विलसत्तदीक्षण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमातदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदस्त्वमेणाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेभ्य सेहे अमृतं कलशे वहन्कराभ्याम् अखिलार्त्युं मारुतत्लयेश ओम नमो भगवते वासुदेव धन्वन्तराये अमृतकलशहस्ताय सर्वमय विनाशनाय त्रैलोकनाथाय श्री महाविष्णवे नमः। उद्गच्छस्तव करादमृतं हरत्सु दैत्येषु तान शरणाननुनीय देवान् सद्यस्तिरोदधि तदेव भवत्प्रभावात् उद्यत्स्वयुध्य कलहादिति च बभूवुः श्यामौरुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षिभिः विभजस्व सुधामिमामित्यारूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधाकलशमेषु ददत्सु सात्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाण पंक्तिप्रभेद विनिवेशित तदेव दैत्याः लीला विलासगतिभिः समधास्तुतान्ताम् अस्मास्त्रियं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्या स्वर्भानुमध्य परिपीत सुधौ व्यलावीः त्वत्तः सुधाहरण योग्य फलं परेषु दत्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथमोच्यति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथ मालिमुखाञ्जघन्थ शक्रो जघान बलिजम्भबलान् सपाकान् शुष्कार्धदुष्करबधेन मुचौ च लूने फेनेन नारद गिराण्यनुरोढरन् त्वम् योषावपुर्धनुज मोहनमाहितन्ते श्रुत्वा विलोकनु कुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतं त्वमथोऽतिरोधाः आरामसीमनि च कन्दुकघातलीलालोलायमाननयनाङ्कमनीं मनोज्ञाम् त्वामेष वीक्ष विगलद्वसनां मनो भूवेगादनङ्करिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवती मुपधाव्य देवो वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्तु मववात निकेतनाथ स्वामी शरणमय्यप्पा। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीन सुरान्त्रिलोकीं चक्रे वशेष तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा तङ्काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहमचरत्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमचेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्य रूपं सा द्वादशी श्रवण पुण्य दिने भवन्तम् ओम श्री महाविष्णवे नमः। पुण्याश्रमं
तमभिवर्ष्यति पुष्पवर्षैर्हर्षाकुले सुरगणे कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पटुतमौ वटुरूपमाधार बोलो श्री वामन देव भगवान की जय। तावत् प्रजापति मुखैरुपनीय मौञ्जी दण्डाजिनाक्षवलयादिभिरर्च्यमानः ते दीप्यमानव पुरीश कृताग्निकार्यस्त्वं प्रास्थिता बलिग्रहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राग्व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणाथमिवादधानो दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालामासे दुषित्वैरुचातवरुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत्कुमारो योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः स्वां रम्य रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृतिः परिणिज्य पादौ तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया कृतुभिर्द्विजेषु विश्वासतोऽनुतदिदन्तितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेथाः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते। Hari Om, everyone. Awesome. So well done. And so within time. Excellent, I must say. This whole thing was very beautifully done. Everybody has come also with such great efforts. Lovely altars. And it was better than last time. I don't know whether you all felt it that way, that you all were much better than before. And there was a lovely confidence as well. So amazing. So now we have, instead of finishing at 6:30, we have finished at about 6:40 plus. So we should still improve on that. Still, we should get faster. It is still, in a way, slow, but slow in the sense with the regular chanters. But with your speed, this is amazing. So you all have, everybody has done it excellent, I should say. Not a single soul this time has missed out in anything. So fantastic. But we need more speed. Then only it will finish. Then, because later on, when the bigger verses come, and it is going to be slow. So still we should be before 6:30. We start at 5, like 5:25 only we should try to finish. So about 10-15 minutes early if we can do. Excellent. Very well done. Small pronunciations are there here and there, which will come with practice. Wherever you have figured out that, okay, the tongue is not turning here fast enough, then you should pick up those words and you should practice. Rest, everything is only by practice. The learning part, you all have done excellent. So pat your backs. Well done. Good. So now we'll see if next, when we will do it at 35 or 40, we will decide. Then probably we can divide it over 2 days then, 1 to 20 and 21 to 40 probably. We'll see how we can go about it. Okay. So now let's end this session, join Daily Gita and thereafter Ekanathi Bhagavad session. Okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Krishnarpanamastu. Hari Om, everyone. I'm all smiles. This was so lovely done. Excellent. Thank you, everyone. Thank you, Varsha Thank you, ji. Varsha. Thank you. All your teaching Hari Om, Varsha. and Thank encouragement. you. Thank you. Thank you so much. Thank you. Thank you so much. Thank you, Varsha ji. Thank you very, very much. Thank you, Varsha ji. Thank you, Hari Ji. Om. Amazing. That was lovely. Within a short notice, you did that. Amazing, Devika ji.
All there is said, chanted given us the also well. confidence. You have given us the confidence to do it. Oh, no, it's yours. Efforts, efforts. All your efforts. In this, I am not playing any role. The individual effort is shining. And Lakshmi ji, kids are so awesome. My God, one better than other, one better than other. And they have like all thanks to you for all the training and all the encouragement that you've given them. Not me. You are getting it done from them, and they are awesome. What amazing! The little one is too Because good. like all the Parayanam that you tell them to do, they really like, they enjoy. So it's like, I don't really have to push them. They just do it. I just tell them and they are happy. They are like, they tell, I want to do this. I want to do this chapter. So yeah. Amazing, amazing. Too good, too good. Each one is unique. All are equivalent in chanting, but there is a uniqueness. Each one is best. So normally we say one is best. No, Anika has her own. Arjun has his own lovely smoothness and confidence. And Anish, he has got some power in his chanting. His rendition, oh my boy, amazing. Lovely. Thoroughly enjoyed. Excellent. Thank you, everyone. Amazing. Lovely to see you all. Thank you, Dr. Varsha. Hari Om. Thank you. Hari Om ji. Hari Om. Thank you, Varsha ji. Thank you, ji. Hari Om. Hari Om, Varsha. Thank you so much. Oh, Vane. Thank you. Bhari like jala. Sand jala. Full to गेलंय. मागे कसं नाही तुम्ही प्रॅक्टिस करून येता आले त्याच हांव कसं करणे भारी छंद झाला भारी छंद झाला Thank you. So that's what this is. Everyone.